नमस्कारः। मम नाम निरञ्जनः। अहं चिक्कमगळूरुजिल्लायाः रागोड् इति ग्रामके कृषिवृत्तिं कुर्वन् वसन् अस्मि। इदानीम् अहम् अत्र सभायाम् उपस्थितान् आचार्यान् तथैव गुरून् नमस्कृत्य वाल्मीकिकृत संक्षेपरामायणे 48तमश्लोकस्य उत्तरार्धभागस्य तथैव 49तमश्लोकस्य पूर्वार्धभागस्य अनुवादं करोमि। आदौ श्लोकं पठामि। वने तस्मिन् निवसता जनस्थाननिवासिनां रक्षसां निहतान्यासन् सहस्राणि चतुर्दश। इदानीं पदच्छेदः। वने तस्मिन् निवसता जनस्थाननिवासिनां रक्षसां निहतानि आसन् सहस्राणि चतुर्दश। इदानीम् अन्वयः। तस्मिन् वने निवसता जनस्थाननिवासिनां सहस्राणि रक्षसां निहतानि आसन्। इदानीं पदस्वरूपाणि समासाश्च। वने आकारनपुंसकलिङ्गः सप्तमी विभक्तिः एकवचनं। तस्मिन् दकारनपुंसकलिङ्गः सप्तमी विभक्तिः एकवचनं। तस्मिन् निवसता नि इत्युपसर्गपूर्वकात् वसनिवासे धातोः तप्रत्ययान्तशब्दः तृतीया विभक्तिः एकवचनं। शत्रुप्रत्ययान्तशब्दः तृतीया विभक्तिः एकवचनं। जनस्थाननिवासिनां जनन्तीति निवसन्तीति जनस्थाननिवासिनः तेषां जनस्थाननिवासिनां रक्षसां जनस्थाननिवासिनां नकारान्तपुंसक पुल्लिङ्गः षष्ठी विभक्ति बहुवचनं। रक्षसां सकारान्तपुंसकलिङ्गः षष्ठी विभक्ति बहुवचनं। निहतानि नि इत्युपसर्गपूर्वकात् हनहिंसागत्योः धातोः तप्रत्ययान्तशब्दः नपुंसकलिङ्गः प्रथमा विभक्तिः बहुवचनम्। आसन् असभुवि धातोः लङ् लकारः प्रथमपुरुषः बहुवचनं। निहतानि आसन् सहस्राणि चतुर्दश नपुंसकलिङ्गः प्रथमा विभक्तिः बहुवचनम्। इदानीं तात्पर्यं। तस्मिन् वने निवसता रामेण रामः दण्डकारण्यं प्रविश्य तत्र अग्निसदृशान् ऋषीन् पीडयतः राक्षसान् सहस्रान् सर्वान् ऋषीन् संरक्षितवान्। सम्पूर्णं। श्रीकृष्णार्पणमस्तु। निवासिनाम् इति शब्दः कथं चालयन्ति? शब्दरूपाणि वा? एवं सत्यं। निवासिन् इति शब्दः निवासिनौ निवासिनः निवासिनं निवासिनौ निवासिनः निवासिना निवासिभ्यां निवासिभिः निवासिने निवासिभ्यां निवासिभ्यः निवासिनः निवासिभ्यां निवासिभ्यः निवासिनः निवासिनोः निवासिनां निवासिनी निवासिनोः निवासिषु। समीचीनं वा? समीचीनं। धन्यवादः।